जानकीकान्तस्मरणं जय जय राम राम। अष्टमः सर्गः। श्रीहरये नमः। तदस्य मध्ये भवनस्य समुत्थितं महद्विमानं बहुरत्नचित्रितं प्रतप्तजाम्बूनदजालकृत्रिमं ददर्श वीरः पवनात्मजः कपिः। श्रीहरये नमः। ततस्य मध्ये भवनस्य संस्थितं महद्विमानं बहुरत्नचित्रितं प्रतप्तजाम्बूनदजालकृत्रिमं ददर्श वीरः पवनात्मजः कपिः। तदप्रमेया प्रतिकारकृत्रिमं कृतं स्वयं साध्विति विश्वकर्मणा दिवं गतं वायुपथे प्रतिष्ठितं व्यराजतादित्य पथस्य लक्ष्मवत्। न तत्र किञ्चिन्न कृतं प्रयत्नतः न तत्र किञ्चिन्न महार्घरत्नवत्। न ते विशेषा नियतास्तुरेष्वपि न तत्र किञ्चिन्न महाविशेषवत्। तपःसमाधानपराक्रमार्जितं मनःसमाधानविचारचारिणम् अनेकसंस्थानविशेषनिर्मितं ततस्ततस्तुल्यविशेषदर्शनं मनःसमाधाय तु शीघ्रगामिनं दुरावरं मारुततुल्यगामिनं महात्मनां पुण्यकृतां महर्धिनां यशस्विनामग्र्यमुदामिवालयम्। विशेषमालम्ब्य विशेषसंस्थितं विचित्रकूटं बहुकूटमण्डितं मनोभिरामं शरदिन्दुनिर्मलं विचित्रकूटं शिखरं गिरेर्यथा। वहन्ति यं कुण्डलशोभितानना महाशना व्योमचरा निशाचराः निवृत्तविध्वस्तविशाललोचनाः महाजवाः भूतगणाः सहस्रशः। वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः। श्रीहरये नमः। वसन्तपुष्पोत्करचारुदर्शनं वसन्तमासादपि कान्तदर्शनं सपुष्पकं तत्र विमानमुत्तमं ददर्श तद्वानरवीरसत्तमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पुष्पकानुवर्णनं नाम अष्टमः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।